असदन्नेता एता असदन् सुकृतस्य सुकृतस्य असदन्नेता एता असदन् सुकृतस्य असदन् सुकृतस्य सुकृतस्य असदन् असदन् सुकृतस्य लोके लोके सुकृतस्य असदन् असदन् सुकृतस्य लोके सुकृतस्य लोके लोके सुकृतस्य सुकृतस्य लोके तास्ता लोके सुकृतस्य सुकृतस्य लोके ताः सुकृतस्येति सुकृतस्य लोके तास्ता लोके लोके ता विष्णो विष्णोता लोके लोके ता विष्णो विष्णोतास्ता विष्णो पाहि पाहि विष्णोतास्ता विष्णो पाहि विष्णो पाहि पाहि विष्णो विष्णो पाहि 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 विष्णो विष्णो पाहि पाहि
विष्णो इति विष्णो पाहि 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 यज्ञं यज्ञं पाहि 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 यज्ञं पाहि यज्ञं यज्ञं पाहि पाहि यज्ञं पाहि पाहि यज्ञं पाहि पाहि यज्ञं पाहि यज्ञं पाहि पाहि यज्ञं यज्ञं पाहि यज्ञपतिं यज्ञपतिं पाहि यज्ञं यज्ञं पाहि यज्ञपतिं पाहि यज्ञपतिं यज्ञपतिं पाहि पाहि यज्ञपतिं पाहि पाहि यज्ञपतिं पाहि पाहि यज्ञपतिं पाहि यज्ञपतिं पाहि पाहि यज्ञपतिं यज्ञपतिं पाहि मां मां पाहि यज्ञपतिं यज्ञपतिं पाहि मां यज्ञपतिमिति यज्ञपतिं पाहि मां मां पाहि पाहि मां यज्ञनियं यज्ञनियं मां पाहि पाहि मां यज्ञनियं मां यज्ञनियं यज्ञनियं मां यज्ञनियं यज्ञनियमिति यज्ञनियं शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति हरिः ओम्।